जय श्री कृष्ण। YouTube चैनल भागवत शिक्षण में आप सभी भागवत प्रेमियों का हार्दिक स्वागत है। भगवान श्री नारायण की साक्षात वांग्मयी शब्द स्वरूपा प्रतिमूर्ति श्रीमद् भागवत जी एवं प्रातः स्मरणीय श्रद्धेय श्री गुरु चरणों में वंदन करते हुए आज हम सभी लोग श्रीमद् भागवत महापुराण चतुर्थ स्कंद के 21वें अध्याय का पाठ मिलकर करेंगे। हरि ओम नमो भगवते वासुदेवाय। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। चिंता संतापहन्तारो यत्पदाम्बुजरेणवः स्वीयानां तान् निजाचार्यान् प्रणमामि मुहुर्मुहुः। अथ एकविंशोऽध्यायः। मैत्रेय उवाच मौक्तिकैः कुसुमसृग्भिर्दुकूलैः स्वर्णतोरणैः महासुरभिर्धूपैर्मण्डितं तत्र तत्र वै चन्दनाकुरुतोयार्द्र रथ्या चत्वरमार्गवत् पुष्पाक्षतफलैस्तोक्मैर्लाजैरर्चिभिरर्चितं सवृन्दैः कदलीस्तम्भैः पूगपूतैः परिष्कृतं तरुपल्लवमालाभिः सर्वतः समलङ्कृतम् प्रजास्तं दीपवलिभिः संभृताशेषमङ्गलैः अभेयुर्मृष्टकन्याश्च मृष्टकुण्डलमण्डिता शङ्खदुन्दुभिघोषेण ब्रह्मघोषेण चर्त्विजां विवेश भवनं वीर स्तूयमानो गतस्मयः पूजितः पूजयामास तत्र तत्र महायशः पौराञ्जानपदास्तास्तान् प्रीतः प्रियवरप्रदः स एव मादिन्यनवद्यचेष्टितः कर्माणि भूयांसि महान् महत्तमः कुर्वन् शशासावनिमण्डलं यश स्फीतं निधायारुरुहे परं पदम्। सूत उवाच तदादिराजस्य यशो विजृम्भितं गुणैरशेषैर्गुणवत्सभाजितं क्षत्ता महाभागवतः सदस्पते कौशारविं प्राह गृणन्तमर्चयन्। विदुर उवाच सोऽभिषिक्तः पृथुर्विप्रैर्लब्धाशेषसुरार्हणः बिभ्रत्स वैष्णवं तेजो बाह्वोर्याभ्यां दुदोहगाम् कोऽन्वस्य कीर्तिं न शृणोत्यभिज्ञो यद्विक्रमोच्छिष्टमशेषभूपा लोका सपाला उपजीवन्ति काम मद्यापि तन्मे वद कर्म शुद्धम्। मैत्रेय उवाच गंगा यमुनयोर्नद्यो रन्तरा क्षेत्रमावसन् आरब्धानेव बुभुजे भोगान् पुण्यजिहासया सर्वत्रा स्खलिता देश सप्तद्वीपैकदण्डधृक् अन्यत्र ब्राह्मणकुला दन्यत्राच्युतगोत्रतः एकदासीन्महासत्र दीक्षा तत्र दिवौकसां समाजो ब्रह्मर्षीणां च राजर्षीणां च सत्तमा तस्मिन्नर्हत्सु सर्वेषु स्वर्चितेषु यथार्हतः उत्थितः सदसो मध्ये ताराणामोडुराडिव प्रांशुपीनायत भुजो गौरः कञ्जारुणे क्षणः सुनासा सुमुखः सौम्य पीनांसा सुद्विजस्मितः व्यूढवक्षा बृहच्छ्रोणिर्बलिवल्गुदलोदरः आवर्तनाभिरोजस्वी काञ्चनोरुरुदग्रपात् सूक्ष्मवक्रासितस्निग्ध मूर्धज कम्बुकन्धरः महाधने दुकूलाग्रे परिधायोपवीय च
व्यञ्जिता शेषगात्रा श्रीर्नियमे न्यस्तभूषणः कृष्णाजिनधरः श्रीमान् कुशपाणिकृतोचितः शिशिरस्निग्धताराक्ष समैक्षत समन्ततः ऊचिवान्निदमुर्वीश सदः संहर्षयन्निव चारुचित्रपदं श्लक्ष्णं मृष्णं गूढमविक्लवं सर्वेषामुपकारार्थं तदा अनुवदन्निव राजोवाच सभ्या शृणुत भद्रं वा साधवो य इहागता सत्सु जिज्ञासुभिर्धर्म मा वेद्यं स्वमनीषितम् अहं दण्डधरो राजा प्रजानामिह योजितः रक्षिता वृत्तिदः स्वेषु सेतुषु स्थापिता पृथक् तस्य मे तदनुष्ठाना ध्यानाहुर्ब्रह्मवादिनः लोकास्युः कामसन्दोहा नियस्य तुष्यति दिष्टदृक् य उद्धरेत् करं राजा प्रजाधर्मेष्वशिक्षयन् प्रजानां समलं भुङ्क्ते भगं च स्वं जहाति सः तत्प्रजा भर्तृपिण्डार्थं स्वार्थमेवानसूयवः कुरुताधोक्षजधियस्तर्हि मेऽनुग्रहः कृतः यूयं तदनुमोदध्वं पितृदेवर्षयो मला कर्तुः शास्तुरनुज्ञातुस्तुल्यं यत्प्रेत्य तत्फलम् अस्ति यज्ञपतिर्नाम केषाञ्चिदर्हसत्तमः इहामुत्र च लक्ष्यन्ते ज्योत्स्नावत्यः क्वचिद् भुवः मनोरुत्तानपादस्य ध्रुवस्यापि महीपते प्रियव्रतस्य राजर्षे रङ्गस्यास्मत्पितुः पितुः ईदृशानामथान्येषा मजस्य च भवस्य च प्रह्लादस्य बलेश्चापि कृत्यमस्ति गदाभृता दौहित्रादीन् ऋते मृत्यो शोच्यान् धर्मविमोहितान् वर्गस्वर्गापवर्गाणां प्रायेणैकात्म्यहेतुना यत्पादसेवाभिरुचिस्तपस्विना मशेषजन्मोपचितं मलं धिया सद्यः क्षिणोत्यन्वहमेधति सति यथा पदाङ्गुष्ठविनिसृता सरेत् विनिर्धुताशेषमनोमलपुमा न सङ्गविज्ञानविशेषवीर्यवान् यदङ्घ्रिमूले कृतकेतना पुनर्न संसृतिं क्लेशवहां प्रपद्यते तमेव यूयं भजतात्मवृत्तिभिर्मनोवचः कायगुणैः स्वकर्मभिः अमायिनः कामदुगाङ्घ्रिपङ्कजं यथाधिकारा वसितार्थसिद्धयः असाविहानेकगुणो गुणोध्वर पृथग्विध द्रव्यगुणक्रियोक्तिभिः सम्पद्यतेऽर्थाश्रयलिङ्गनामभिर्विशुद्धविज्ञानघनस्वरूपतः प्रधानकालाशयधर्मसङ्ग्रहे शरीर एष प्रतिपद्य चेतनां क्रियाफलत्वेन विभुर्विभाव्यते यथा नलो दारुषु तद्गुणात्मकः अहो ममामि वितरन्त्यनुग्रहं हरिं गुरुं यज्ञभुजामधीश्वरम् स्वधर्मयोगेन यजन्ति मामका निरन्तरं क्षोणितले दृढव्रता मा जातु तेजा प्रभवेन्महर्दिभिर्स्थितिक्षया तपसा विद्यया च देदीप्यमाने जितदेवतायां कुले स्वयं राजकुलाद्विजानाम् ब्रह्मण्यदेवः पुरुषः पुरातनो नित्यं हरिर्यच्चरणाभिवन्दनात् अवाप लक्ष्मी मनपायिनीं यशो
जगत्पवित्रं च महत्तमाग्रणी यत्सेवया शेषगुहाशयस्वराड् विप्रप्रियस्तुष्यति काममीश्वरः तदेव तद्धर्मपरैर्विनीतैः सर्वात्मना ब्रह्मकुलं निषेव्यताम् पुमान् लभेता नतिवेलमात्मनः प्रसीदतोऽन्त्यन्तशमं स्वतः स्वयं यन्नित्यसम्बन्धनिषेवया तथा परं किमत्रास्ति मुखं हविर्भुजाम् अश्नात्यनन्तः खलु तत्त्वकोविदैः श्रद्धाहुतं यन्मुख इज्जनामभे न वै तथा चेतनया बहिष्कृते हुताशने पारमहंस्य पर्यगुः यद्ब्रह्म नित्यं विरजं सनातनं श्रद्धा तपो मङ्गलमौन संयमै समाधिना बिभ्रतिहार्थदृष्टये यत्रेदमादर्श इवावभासते तेषामहं पादसरोजरेणो मार्या वहेयाधिकिरीटमायुः नियम नित्यदा बिभ्रत आशु पापं नश्यत्यमुं सर्वगुणा भजन्ति गुणायनं शीलधनं कृतज्ञं वृद्धाश्रयं संवृणतेऽनुसम्पदः प्रसीदतां ब्रह्मकुलं गवां च जनार्दन सानुचरश्च मह्यम् मैत्रेय उवाच इति ब्रुवाणं नृपतिं पितृदेवद्विजातयः तुष्टुवुर्हृष्टमनसः साधुवादेन साधवः पुत्रेण जयते लोकानिति सत्यवती श्रुतिः ब्रह्मदण्डहतः पापो यद्वेनोत्यतरत्तमः हिरण्यकशिपुश्चापि भगवन्निन्दया तमः द्विविक्षु रत्यगात्सूनो प्रह्लादस्यानुभावतः वीरवर्यपितः पृथिव्या समः सञ्जीव शाश्वतिः यस्ये दृश्यच्युते भक्तिः सर्वलोकैकभर्तरे अहो वयं ह्यद्यपवित्रकीर्ते त्वयैव नाथेन मुकुन्दनाथा य उत्तमश्लोकतमस्य विष्णोर्ब्रह्मण्यदेवस्य कथां व्यनक्ति नात्यद्भुतमिदं नाथ तव जीव्यानुशासनं प्रजानुरागो महतां प्रकृतिः करुणात्मनाम् अद्य नस्तमसः पारस्त्वयोपासादितः प्रभो भ्राम्यतां नष्टदृष्टीनां कर्मभिर्दैव संगितैः नमो विवृद्धसत्त्वाय पुरुषाय महीयसे यो ब्रह्म क्षत्रमाविश्य बिभर्तीदं स्वतेजसा। ओम नमो भगवते वासुदेवाय। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे एकविंशोपारायण भगवते श्रीमन्नारायणार्पणमस्तु।